श्रीगायत्री अष्टोत्तरशतनामस्तोत्रम् ॐ तरुणादित्यसङ्काशायै नमः ॐ सहस्रनयनोज्ज्वलायै नमः ॐ विचित्रमाल्याभरणायै नमः हिनाचलवासिन्यै नमः ॐ वरदाभयहस्ताब्जायै नमः ॐ रेवातीरनिवासिन्यै नमः ॐ प्रणित्ययविशेषज्ञायै नमः यन्त्राकृतविराजितायै नमः ॐ भद्रपादप्रियायै नमः ॐ गोविन्दपदगामिन्यै नमः ॐ देवर्षिगणसन्तुष्टाय नमः ॐ वनमालाविभूषितायै नमः ॐ स्यन्दनोत्तमसंस्थानाय नमः ॐ धीरजीमूतनिस्वनाय नमः ॐ मत्तमातङ्गगमनायै नमः ॐ हिरण्यकमलासनायै नमः ॐ धीजनाधारनिरतायै नमः ॐ योगिन्यै नमः ॐ योगधारिण्यै नमः ॐ नटनाट्यैकनिरतायै नमः ॐ प्रणवाद्यक्षरात्मिकायै नमः ॐ चोरचारक्रियासक्तायै नमः ॐ दारिद्र्यच्छेदकारिण्यै नमः ॐ यादवेन्द्रकुलोद्भूतायै नमः ॐ तुरीयपथगामिन्यै नमः ॐ गायत्र्यै नमः ॐ गोमत्यै नमः ॐ गङ्गायै नमः ॐ गौतम्यै नमः ॐ गरुडासनायै नमः ॐ गेयगानप्रियायै नमः ॐ गौर्यै नमः ॐ गोविन्दपदपूजितायै नमः ॐ गन्धर्वनगराकारायै नमः ॐ गौरवर्णायै नमः ॐ गणेश्वर्यै नमः श्रयायुणवत्यै नमः ॐ गह्वर्यै नमः ॐ गणपूजितायै नमः ॐ गुणत्रयसमायुक्तायै नमः ॐ गुणत्रयविवर्जितायै नमः ॐ गुहावासायै नमः ॐ गुणाधारायै नमः ॐ गुह्यायै नमः ॐ गन्धर्वरूपिण्यै नमः ॐ गार्ग्यप्रियायै नमः ॐ गुरुपदायै नमः ॐ गुह्यलिङ्गाङ्गधारिण्यै नमः ॐ सात्र्यै नमः ॐ सूर्यतनयायै नमः ॐ सुषुम्नानाडिभेदिन्यै नमः ॐ सुप्रकाशायै नमः ॐ सुखासीनायै नमः ॐ सुमत्यै नमः ॐ सुरपूजितायै नमः ॐ सुषुप्त्यवस्थायै नमः ॐ सुदत्यै नमः ॐ सुन्दर्यै नमः ॐ सागराम्बरायै नमः ॐ सुधां सुधांशुबिम्बवदनाय नमः ॐ सुस्तन्यै नमः ॐ सुविलोचनायै नमः ॐ सीतायै नमः ॐ सर्वाश्रयायै नमः ॐ सन्ध्याय नमः ॐ सुफलायै नमः ॐ सुखदायिन्यै नमः ॐ सुभ्रुवे नमः ॐ सुवासायै नमः ॐ शुश्रोण्यै नमः ॐ संसारार्णवतारिण्यै नमः ॐ सामगानप्रियाय नमः ॐ साध्व्यै नमः ॐ सर्वाभरणभूषिताय नमः ॐ वैष्णव्यै नमः ॐ विमलाकारायै नमः ॐ महेन्द्रिय नमः ॐ मन्त्ररूपिण्यै नमः ॐ महालक्ष्म्यै नमः ॐ महासिद्ध्यै नमः ॐ महामायायै नमः ॐ महेश्वर्यै नमः ॐ मोहिन्यै नमः ॐ मदनाकारायै नमः ॐ मधुसूदनचोदितायै नमः ॐ मीनाक्ष्यै नमः ॐ मधुरावासायै नमः ॐ नागेन्द्रतनयायै नमः ॐ उमायै नमः ॐ त्रिविक्रमपदाक्रान्ताय नमः ॐ त्रिस्वराय नमः ॐ त्रिविलोचनायै नमः ॐ सूर्यमण्डलमध्यस्थायै नमः ॐ चन्द्रमण्डलसंस्थितायै नमः ॐ वह्निमण्डलमध्यस्थायै नमः ॐ वायुमण्डलसंस्थितायै नमः ॐ ोममण्डलमध्यस्थायै नमः ॐ चक्रिण्यै नमः ॐ चक्ररूपिण्यै नमः ॐ कालचक्रवितानस्थायै नमः ॐ चन्द्रमण्डलदर्पणायै नमः ॐ ज्योत्स्नातपानुलिप्ताङ्ग्यै नमः ॐ महामारुतवीजितायै नमः ॐ सर्वमन्त्राश्रयायै नमः ॐ धेनवे नमः ॐ पापग्न्यै नमः ॐ परमेश्वर्यै नमः श्रीगायत्री अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्